संस्कृत भाषा शिक्षण में आप सबका स्वागत है। पूर्व पाठ में हमने विशेषण और विशेष्य के बारे में जानकारी प्राप्त की। इस पाठ में हम लोग उपसर्गों के बारे में जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। पूर्वतन पाठे वयं विशेषण विशेष्य भावं सम्यक् ज्ञातवन्तः। तयोः मध्ये विशेषण विशेष्ययोः मध्ये समानलिङ्गत्वं, समानवचनत्वं, समानविभक्तिकत्वम् आवश्यकम् इत्यपि सम्यक् ज्ञातवन्तः, अभ्यासमपि कृतवन्तः। एतस्मिन् पाठे वयम् एकं नूतनम् अंशं जानीमः। अहं द्वित्राणि वाक्यानि लिखामि, तानि वाक्यानि परिशीलयन्तु। एतानि वाक्यानि पठन्तु। माता पुस्तकम् आनयति, पिता पुत्रं प्रहरति, एषः गीतम् अनुवदति। एतेषु वाक्येषु क्रियापदं यत् प्रयुक्तम् अस्ति तत्र कश्चन विशेषः अस्ति। अहम् अन्यानि अपि द्वित्राणि वाक्यानि वदामि। एषा सोपानानि अवतरति, माता शिशुं वृक्षम् आरोपयति, भगिनी जलम् उद्धरति। एतेषु वाक्येषु क्रियापदे कश्चन विशेषः अस्ति। कः सः विशेषः? अत्र क्रियापदात् पूर्वं, धातोः पूर्वं आ, प्र, अनु इत्यादीनि रूपाणि प्रयुक्तानि सन्ति। एते प्र इत्यादयः उपसर्गाः इति कथ्यन्ते। एते उपसर्गाः इति कथ्यन्ते। अद्य वयम् उपसर्गविषये अधिकं ज्ञानं प्राप्नुमः। प्र इत्यादयः, प्रादयः उपसर्गाः इति वयं ज्ञातवन्तः। आहत्य 22 उपसर्गाः सन्ति। ते के इति अत्र लिखितमस्ति। वयम् इदानीं पठामः। परा, अव, सम्, अनु, आ, निस्, निर्, दुस्, दुर्, वि, आ, नि, अधि, अवि, अति, सु, उत्, अधि, प्रति, परि, उप। आहत्य कति सन्ति? 22 सन्ति। पुत्रः पितरम् अनुकरोति, पुत्री मातरम् अनुसरति, रामः रावणं संहरति। एतानि अन्यानि कानिचित् उदाहरणानि। क्रियापदात् पूर्वम् उपसर्गः अस्ति अत्र सर्वत्र। इदानीं भवत्यः कानिचित् वाक्यानि वदन्तु यत्र क्रियापदात् पूर्वम् उपसर्गः भवेत्। भवती आरम्भं करोतु। मम अनुजः माम् अनुगच्छति। कः उपसर्गः? अनु। उत्तमम्। अहं विचिन्तयामि। विचिन्तयामि, कः उपसर्गः? वि। उपेन्द्रः आसन्दात् उत्तिष्ठति।
सा वाटिकायां विहरति। अहं वस्त्रं प्रक्षालयामि। सः गृहं प्रति गच्छति। गृहं प्रति गच्छति। कः उपसर्गः? प्रति। गुरुः शिष्यस्य चिन्तां परिहरति। कृष्णः कंसं संहरति। अहं पुस्तकं संस्थापयामि। समीचीनम्। शिक्षकः छात्रं निर्दिशति। चोरः धनम् अपहरति। अपहरति। पुनः वदतु। चोरः धनम् अपहरति। सा नृत्यस्य शैलीं परिवर्तयति। देवः दुःस्वप्नं निवारयति। प्र, परा इत्यादि 22 उपसर्ग हैं। धातु के पहले ये जोड़े जाते हैं। उपसर्ग जोड़ने से धातु का अर्थ में परिवर्तन होता है। जैसे गच्छति जाता है, आगच्छति आता है। वयम् इदानीं तादृशम् एकम् अभ्यासं कुर्मः यत्र उपसर्गः समानः भवति, क्रियापदानि भिन्नानि भवन्ति। अत्र उपसर्गः कः? क्रियापदानि भिन्नानि सन्ति। एकवारं वदन्तु। उपसर्गस्य उपयोगं कृत्वा क्रियापदं पूर्णतया उच्चारणीयम्। उच्चारयन्तु। प्रदर्शयति, प्रचलति, प्राप्नोति, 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 प्रशंसति, प्रविशति। एतेषां क्रियापदानाम् अर्थं भवत्यः जानन्ति एव। एतेषां प्रयोगं कृत्वा वाक्यानि वदन्तु। इदानीं कार्यक्रमः प्रचलति। सुलेखा अमेरिका प्रदेशे भरतनाट्यं प्रदर्शयति। सा आवासं प्रविशति। सा विद्यां प्राप्नोति। गुरुः शिष्यां प्रशंसति। बहु समीचीनम्। इदानीं द्वितीयम् अभ्यासं कुर्मः। अत्र अनु उपसर्गः अस्ति। प्रथमम् उच्चारयन्तु। अनुगृह्णाति, अनुइष्यति, अनु इष्यति, अन्विष्यति। वदन्तु। अन्विष्यति, उत्तमम्। अनुगच्छति, अनुभवति, अनुसरति। एतेषामपि क्रियापदानाम् अर्थं भवत्यः जानन्ति एव। इदानीम् एतेषाम् उपयोगं कृत्वा वाक्यानि वक्तव्यानि। भवत्यः वदन्तु। भवती आरम्भं करोतु। ललिता देवी अस्मान् अनुगृह्णाति। उत्तमम्। सः फलम् अन्विष्यति। शिष्यः गुरुम् अनुगच्छति। अहं ताम् अनुसरामि। सा सन्तोषम् अनुभवति। इदानीं तृतीयम् अभ्यासं कुर्मः। अत्र सम् उपसर्गः प्रयुक्तः अस्ति। क्रियापदानि कथं भवन्ति वदामः। समर्थयति, सम्पादयति, संगृह्णाति, सञ्चिनोति, समर्पयति। एतेषामपि अर्थं जानन्ति एव। वाक्यानि वदन्तु। शङ्कराचार्यः अद्वैतसिद्धान्तं समर्थयति। सः देवाय पुष्पाणि समर्पयति। समर्पयति। वणिक् धनं सम्पादयति। मधुमक्षिका मधु संगृह्णाति। एतावत्पर्यन्तं यान् अभ्यासान् कृतवन्तः तत्र उपसर्गः समानः आसीत्, क्रियापदानि भिन्नानि आसन्। इदानीम् एकम् अभ्यासं कुर्मः यत्र क्रियापदं समानम् अस्ति, उपसर्गाः भिन्नाः सन्ति। अत्र नयति इति क्रियापदम् अस्ति, उपसर्गाः भिन्नाः सन्ति। प्रथमम् उच्चारणं कुर्वन्तु। आनयति, अनुनयति,
इदानीम् अन्येन क्रियापदेन अभ्यासं कुर्मः। अत्र हरति इति क्रियापदम् अस्ति। भिन्नाः उपसर्गाः सन्ति। एकवारम् उच्चारयन्तु। प्रहरति, संहरति, अपहरति, परिहरति, विहरति, आहरति। एक ही उपसर्ग को कई धातुओं के साथ जोड़कर भी वाक्य बनाया जा सकता है तथा एक ही धातु के साथ कई उपसर्गों को जोड़कर भी वाक्य बनाया जा सकता है। उपसर्गाणां विषये एतत् अस्माभिः ज्ञातव्यम् अस्ति। एतत् क्रियापदम् अस्ति। क्रियापदस्य मूलं धातुः। उपसर्गाः धातोः पूर्वं भवन्ति। उपसर्गाणां योजनेन धातोः अर्थः अपि परिवर्तते। भिन्न भिन्न प्रकारेण धातोः अर्थस्य परिवर्तनं भवति। उपसर्गः धातोः अर्थम् अन्यत्र नयति इति एकः श्लोकः अस्ति। वयम् इदानीं तं श्लोकं पठामः। उपसर्गेण धात्वर्थः उपसर्गेण धात्वर्थः बलादन्यत्र नीयते बलादन्यत्र नीयते प्रहाराहार संहार प्रहाराहार संहार विहार परिहारवत्। विहार परिहारवत्। पुनः एकवारं वदामः। उपसर्गेण धात्वर्थः उपसर्गेण धात्वर्थः बलादन्यत्र नीयते बलादन्यत्र नीयते प्रहाराहार संहार प्रहाराहार संहार विहार परिहारवत्। विहार परिहारवत्। श्लोकस्य अर्थः ज्ञायते एव। उपसर्गेण धातोः अर्थः बलात् अन्यत्र नीयते। तस्य उदाहरणानि अपि अत्रैव दर्शितानि सन्ति। हरति हृञ्हरणे इति धातुः अस्ति। ततः निष्पन्नानि रूपाणि अत्र सन्ति। प्रहारः कः अर्थः? ताडनम् इत्यर्थः। आहारः अर्थं वयं जानीमः एव। संहारः वधः इत्यर्थः। विहारः एतस्यापि अर्थं वयं जानीमः। परिहारः कष्टस्य परिहरणम् इत्यादि अर्थः। एकस्य एव धातोः उपसर्गयोगेन अनेके अर्थाः अत्र जाताः सन्ति। उपसर्गः किं करोति इत्यस्मिन् विषयेपि अपरः श्लोकः अस्ति। सः श्लोकः एवम् अस्ति। पाठयामि, वदन्तु। धात्वर्थं बाधते कश्चित् धात्वर्थं बाधते कश्चित् कश्चित् तमनुवर्तते कश्चित् तमनुवर्तते तमेव विशिनष्ट्यन्यः तमेव विशिनष्टन्यः उपसर्गगतिस्त्रिधा। उपसर्गगतिस्त्रिधा। तन्नाम केचन उपसर्गाः धातोः अर्थं बाधन्ते, विपरीतम् अर्थं यच्छन्ति। यथा छात्रः विद्यालयं गच्छति, गमनं। छात्रः विद्यालयात् आगच्छति। आ इति उपसर्गयोजनेन गच्छति इत्यस्य विरुद्धः अर्थः आगतः, आगच्छति। एवमेव कश्चित् तमनुवर्तते। केचन उपसर्गाः धातोः अर्थमेव अनुसरन्ति। बालः वदति, बालः संवदति, वदति इत्येव अर्थः, तमेव अर्थम् अनुसरति।
तमेव विशिनष्टि अन्यः अन्ये केचन उपसर्गाः तमेव अर्थं विशेषतया वदन्ति यथा छात्रः पठति छात्रः प्रपठति प्रकर्षेण पठति पुनः पुनः पठति इत्यर्थः तमेव अर्थं विशेषतया कथयति एवं उपसर्गस्य अर्थाः त्रिधा भवन्ति इति अत्र वर्णितम् अस्ति वयं यदा सोपसर्गाणां नाम उपसर्गसहितानां धातूनां प्रयोगं कुर्मः तदा विशेषतया क्त्वा प्रत्ययान्त रूपाणां प्रयोगसमये जागरूकैः भवितव्यम् सर्वेषां धातूनां क्त्वा प्रत्ययः भवति किन्तु सोपसर्गाणां धातूनां तस्मिन् स्थाने लेप् प्रत्ययः भवति लेबन्तम् अव्ययम् इति वयं श्रुतवन्तः एव यथा गच्छति गत्वा इति रूपं भवति आगच्छति आगत्य गत्वा इति क्त्वान्तं रूपम् आगत्य इति लेबन्तं रूपं भवति उपसर्गसहितानां धातूनां लेप् प्रत्ययः भवति लेबन्तानि रूपाणि भवन्ति इदानीं तादृशानि कानिचित् रूपाणि जानीमः अत्र पश्यन्तु हरति उपसर्गरहितं हृत्वा क्त्वान्तं रूपं विहरति उपसर्गसहितम् अस्ति अतः विहृत्य लेबन्तं रूपं वदन्तु सरति श्रुत्वा अनुसरति अनुसृत्य शालयति शालयित्वा प्रक्षालयति प्रक्षाल्य तिष्ठति स्थित्वा उत्तिष्ठति उत्थाय गच्छति गत्वा अवगच्छति अवगम्य गच्छति गत्वा आगच्छति आगत्य इदानीम् उपसर्गसहितं लेबन्तयुक्तम् एकमेकं वाक्यं वक्तव्यं भवती वदतु अहं ग्रन्थालये पुस्तकं संस्थाप्य आगच्छामि अहम् उत्थाय उत्तरं वदामि बहु समीचीनम् अहं लेखनं विलिख्य प्रसिद्धा भवामि शारदा विचिन्त्य कार्यं करोति वयं प्रकृतम् अनुसृत्य गच्छामः समीचीनम् अहं विहृत्य आगच्छामि अहं प्रश्नाम् अवगम्य उत्तरं ददामि अहं पुस्तकम् आनीय पठामि हनुमान् समुद्रम् उल्लङ्घ्य लङ्कानगरं प्रविष्टवान् अहं पुस्तकं विस्मृत्य आगतवती अहं प्रातः उत्थाय पुस्तकं पठामि त्रिवेणी शालातः आगत्य निद्रां कृतवती समीचीनम् अहं चलनचित्रं वीक्ष्य सन्तोषम् अनुभवामि अहं ग्रन्थं परिशील्य वदामि उपसर्ग सहित धातु के आगे त्वा प्रत्यय के स्थान पर ल्यप प्रत्यय का प्रयोग होता है अतः इनका प्रयोग करते समय हमें सावधानी बरतनी चाहिए अलकानगरस्य अधिपतिः कुबेरः महान् धनिकः ऐश्वर्यस्य एव अधिपः सः परन्तु कदाचित् तस्य मनसि अहङ्कारः उत्पन्नः त्रिषु लोकेषु मत्सदृशः धनिकः अन्यः नास्ति इति तस्य मनसि भावः उत्पन्नः सः स्वीयं धनिकत्वं प्रदर्शयितुम् एकं कार्यक्रमं चिन्तितवान् स्वस्य गृहे सः भोजोत्सवं निश्चितवान् तदर्थं भूलोकस्य महाराजान् बहून् आहूतवान् अन्यान् देवान् अपि आहूतवान् भगवतः शिवस्य आह्वानार्थं स्वयमेव
कैलासं गतवान्। शिवं दृष्ट्वा प्रार्थितवान्, भगवन् मम गृहे कश्चन उत्सवः अस्ति, कृपया भोजनार्थम् आगच्छतु इति। परन्तु शिवः उक्तवान्, इदानीमहं तपसि मग्नः अस्मि, आगन्तुं न शक्नोमि इति। तदा कुबेरः पार्वतीं प्रार्थितवान्। पार्वती उक्तवती, पतिः यत्र गच्छति तत्र अहं गच्छामि, सः यदि न आगच्छति अहमपि न आगच्छामि इति। अनन्तरं कुबेरः शिवस्य पुत्रं गणेशं दृष्ट्वा तं प्रार्थितवान्। गणेशः भोजनप्रियः, सः सन्तोषेण एव कुबेरस्य आह्वानम् अङ्गीकृतवान्। निश्चितं दिनमपि आगतं। तस्मिन् दिने गणेशः कैलासात् प्रस्थाय अलकानगरं प्रति आगतवान्। कुबेरः स्वीयं वैभवं दर्शयितुम् इच्छति स्म। सः सहस्रजनानां निमित्तं विशिष्टां भोजनव्यवस्थां कृतवान् आसीत्। बहवः पाचकाः प्रयत्नेन अत्युत्तमं भोजनं सज्जीकृतवन्तः आसन्। बहवः पाचकाः प्रयत्नेन नानाविधानि सुमधुराणि भक्ष्याणि सज्जीकृतवन्तः आसन्। भोजन वितरणार्थं बहवः सेवकाः अपि नियुक्ताः आसन्। सर्वं सज्जम् आसीत्। गणेशः किञ्चिदिव विलम्बेन तत्र प्राप्तवान्। गणेशं दृष्ट्वा नितरां सन्तुष्टः कुबेरः तस्य स्वागतं कृतवान्। आगच्छतु, प्रथमम् अन्येषां भवतः परिचयं कारयामि, अनन्तरं भोजनं कुर्मः इत्युक्तवान्। किन्तु गणेशः तस्य वचनं निराकुर्वन् उक्तवान्, अहम् अत्यन्तं बुभुक्षितः अस्मि, प्रथमं भोजनं करोमि, अनन्तरम् अन्येषां परिचयः भवतु इति। कुबेरः तथैव भवतु इति उक्तवान्। गणेशं भोजनशालां नीतवान्। तत्र भोजनस्य व्यवस्थां कल्पितवान्। सुवर्णस्थालिकायां भोजनं दत्तवान्। परिवेषणार्थं केचन सेवकाः आगतवन्तः। क्रमशः एकैकं परिविष्टवन्तः। गणेशस्य बुभुक्षा आसीत्। सः शीघ्रं शीघ्रं खादनम् आरब्धवान्। सेवकाः विस्मिताः जाताः। किमर्थम् इत्युक्ते, यथा यथा ते परिवेषणं कुर्वन्ति तथा तथा गणेशः सर्वं समापयति। ते झटिति पाकशालां गत्वा पुनरपि आनीतवन्तः, परिविष्टवन्तः। गणेशः तदपि समापितवान्। पुनः तेषां मुखानि दृष्टवान्। सेवकाः पुनः आनीतवन्तः। गणेशः पुनः खादितवान्। एवं पुनः पुनः सेवकाः परिविष्टवन्तः, तथापि गणेशः सर्वं खादितवान्। 100 जनानां निमित्तं सज्जीकृतः पाकः समाप्तः, गणेशस्य भोजनं न समाप्तम्। अल्पेन एव कालेन 100 जनानां निमित्तं सज्जीकृतमपि भोजनं समाप्तम् अभवत्। एतद् दृष्टवतः कुबेरस्य आश्चर्यं जातम्। गणेशः तु पुनः कुबेरम् उक्तवान्, भोः, मम बुभुक्षा इतोपि न उपशान्ता, शीघ्रं भोजनं ददातु, नो चेत् भवन्तमेव खादामि इति उक्तवान्। तदा तु कुबेरः भीतः अभवत्। गणेशः कुबेरस्य समीपमेव आगतवान्। इदानीं भीतः कुबेरः ततः पलायनम् आरब्धवान्। सः शीघ्रं ततः धावन् कैलासं गतवान्। शिवं दृष्ट्वा सः उक्तवान्, भोः, भवतः पुत्रः मां खादितुम् इच्छति, कृपया मां रक्षतु इति। शिवः गणेशस्य मुखं दृष्टवान्, कुबेरमपि दृष्टवान्। हसन् उक्तवान्, वत्स गणेश, भवतः पूर्णोदरं भोजनं दातुं कुबेरस्य सामर्थ्यं नास्ति।
भवान् पाकशालां गच्छतु, अम्बा भोजनं ददाति इति। गणेशः हसन्मुखः सन्नेव पाकशालां गतवान्। कुबेरः लज्जया शिरः अवनमय्य शिवं क्षमां प्रार्थितवान्। ततः अलकानगरं गतवान् च। पुनः कदापि सः स्वस्य धनिकत्वविषये अहङ्कारं न प्रदर्शितवान्। कथायाः अर्थः ज्ञातः वा? आम्, ज्ञातः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ ये पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए